स्नेहलता मूले। स्वागतम सर्वेभ्यः। Now present topic is द्वितीय व्यासमस्ति स्नेहलता मूले पिंगले। महोदय आह्वानं करोमि भवत्याः पत्रिका समर्पणं करोतु इति प्रार्थयामि। भवत्याः परिचयं कृत्वा आरम्भं करोतु इति अभ्यर्थना। नमो नमः। श्रूयते वा ध्वनिः? प्रथमं वीडियो, द्वितीयं भवत्याः परिचयं, तदनन्तरं व्यासमारम्भं करोतु। हाँ हाँ, एकनिमिषम्। नमो नमः महोदय। नमो नमः। नमो नमः। नमो नमः। नमो नमः। अहं डॉक्टर स्नेहलता मूले पिंगले नागपुरे एव निवसामि। अहमत्र भारतीयः वास्तुशास्त्रानुसारं गृहनिर्माणम् इति विषयम् अत्र प्रस्तौमि। भवती किं कार्यं करोति? अहमत्र BA मध्ये संस्कृतं पाठयामि। अत्र एकस्मिन् महाविद्यालये कॉन्ट्रिब्यूटरी रूपेण कार्यं करोमि। अस्तु अस्तु। तर्हि मोबाइल उपरि अत्र प्रेजेंटेशन कर्तुम् इच्छामि। करोतु। आम्। शेयर कर सकती है, स्क्रीन शेयर कर सकती है। हाँ, वो फोन से कर रहे हैं, इस पर हुआ नहीं है। ठीक है, चिंता मत, टेक योर टाइम। అది ఎమ్మెల్యే గారు సహకారం అయిపోయింది. ఇప్పుడు అక్కడ ప్రాబ్లం లేదు, రోడ్స్ ఒకటి ఇష్యూ ఉంది, 2-3 డ్రైనేజీలు ఉన్నాయి, అవన్నీ కూడా మళ్ళీ అన్ని ప్రపోజల్ ఉన్నాయి, అవన్నీ पर इसमें मेल से हुआ नहीं है प्रेजेंटेशन। सर प्रेजेंटेशन हो नहीं पा रहा है इसमें से, फोन में से। अग्रे गच्छ। चिंता मास्तु, आरम्भं करोतु, तदेव आरम्भं करोतु, विना प्रेजेंटेशन आरम्भं करोतु। पेपर विषयस्य नाम अस्ति भारतीयः वास्तुशास्त्रानुसारं गृहनिर्माणम्। अत्र बहूनां विषयाणाम् अन्तर्भावः अत्र कृतमस्ति। यथा विमानं भवनं हरिम्यः धाम निकेतनः प्रासादः सदनं सद्मः गेहः आवासः आलयः निलयः वासः आस्पदः वास्तुः वास्तुकः क्षेत्रः आयतनं वेश्मः मन्दिरं धीष्ण्यकः पदं लयः क्षयः आगारः उद्वासितः इत्यादि नाम्नां प्रसिद्धं गृहमिति। अन्नं वस्त्रं निवासः इति मानवानां प्रमुखासु आवश्यकतासु एकं निवासस्थानमिति। अद्यत्वे यथा निवासस्थानस्य चिन्तनं
अभियांत्रिकी विद्याशाखायां भवति तथा पूर्वाचार्यैः एतस्यैव चिन्तनं वास्तुविद्या इति ज्ञानशाखायां कृतमासीत्। भवननिर्माणं करणीयं चेत् पूर्वं भूखण्डचयनं कृत्वा स्थापत्यविशारदाय आरेखनार्थं दीयते। अनन्तरं गृहनिर्माणविभागात् अनुमतिप्राप्त्यर्थं दीयते। अत्र यद्यपि विशिष्टः क्रमः अस्ति तथापि प्राचीनशास्त्रस्य उपयोगं तत्र भवति एव इति न। तदर्थमेव वास्तुविषयकं शास्त्रजिज्ञासया एव एतस्य शोधनिबन्धस्य लेखनं, येन वाचकेभ्यः भवननिर्माणस्य इच्छा निर्मिता चेत् वास्तुशास्त्रानुसारं शास्त्रशुद्धं भवननिर्माणं कथं भवति इत्यस्य स्थूलं वा ज्ञानं भवेत्। विषय विवेचनं। भवननिर्माणसमये वास्तुशास्त्रदृष्ट्या रचना कथं करणीया इत्यस्य ज्ञानम् अपेक्षते। तदर्थं प्राचीनं नूतनं शास्त्रं पर्यावरणं च एतेषां समतोलं कृत्वा भवननिर्माणं करोति चेत् आरोग्यार्थं हितकरं च निवासस्थानस्य निर्माणं भवितुमर्हति। तदर्थं स्थपतेः लक्षणं, भूमिपरीक्षा कथं करणीया, भूमिग्रहणविधिः कः, वास्तोः आरेखनपद्धतिः का, वास्तुशास्त्रं विज्ञानस्य च कः सम्बन्धः, अभियांत्रिकी तत्त्वानि कानि इत्यादीनां बिन्दूनाम् अत्र अध्ययनं कृतमस्ति। गृहनिर्माणसमये प्रप्रथमं योग्यस्थपतेः चयनं करणीयं। यथा समराङ्गणसूत्रधारे उक्तमस्ति, उत्तमस्थपतेः लक्षणं शास्त्रं कर्मं तथा प्रज्ञाशीलं च क्रियान्वितं लक्ष्यलक्षणयुक्तार्थः शास्त्रनिष्ठो नरो भवेत्। स्थपतिः शास्त्रीयकर्माणां ज्ञाता, बुद्धिशीलसम्पन्नः, क्रियाशीलः, लक्ष्यलक्षणयुक्तं च भवेत्। तन्नरस्य शास्त्रे निष्ठा भवेत्। गृहस्य आरेखनम्, आलेख्यं, लेख्यजातं, काष्ठकर्मस्य चयनं, भवननिर्माणं, पाषाणानां सिद्धतां कर्तुं शिल्पकर्मः इत्यादि गुणैः युक्तः अष्टविधकर्माणां ज्ञाता स्थपतिः पूजनीयो सम्मानाय योग्यं च भवति। ज्ञानवान् वाग्मी कार्येषु निष्ठावान् एभिः गुणैः युक्तः परं शीलविवर्जितः यदि भवति तर्हि सः अयोग्यः। यतः शीलवान् पूजितो लोके शीलवान् साधु सम्मतः, शीलवान् सर्वकर्माः शीलजनः। हरि ओम, हरि ओम। मम श्रोतुं शक्यते वा? Carry on, sorry. क्षम्यताम्। एतादृशः निपुणस्थपतेः चयनं करणीयं यः वास्तुतज्ञः भवेत् एव, परम् अन्य सर्वेषां शास्त्रीयकर्माणां ज्ञाता भवेत्, येन गृहनिर्माणसमये अन्य सर्वेषु कार्येषु अपि तस्य साहाय्यं भवेत्। द्वितीयः अस्ति भूखण्डचयनं। भूखण्डचयनं वर्णाश्रमानुसारेण करणीयम् इत्युक्तमस्ति। यथा अद्यत्वे शिक्षक कॉलोनी, कामगार कॉलोनी भवति तथैव। मनुष्यार्थं निर्मितं स्थायी अस्थायी स्थानं वास्तुः इत्युच्यते। भूमिः, प्रासादः, यानं, शयनं च इति वास्तोः चत्वारः प्रकाराः। प्रासादः, यानं, शयनम् इत्यादीनाम् आधारः भूमिः अस्ति, अतः सा प्रमुखा इति मन्यते। भूपरीक्षा कथं करणीया तद् इदानीम् उक्तमस्ति। भूमेः परीक्षा तस्याः गन्धः, वर्णः, रसः, आकारः, दिशा, शब्दस्पर्शः, संवेदना च एतेषाम् आधारेण भवतु। तद्वारा वर्णाश्रमानुसारेण भूमिग्रहणस्य कथनं वर्तते। तथापि भूगर्भसारात् क्वचित् स्वादु रसान्विता, क्वचित् रसेन हीना च, क्वचित् उष्णा च शीतला। भूमियुक्तं रसहीनम् उष्णं शीतलं च भवति। यथा भूम्याः गर्भः भवति तथैव तत्रत्य भूमिः भवति। तथा च क्वचित् भीकरसत्वाढ्या, क्वचित् सत्त्वखगावृता, क्वचित् अत्यन्त सुखदा, क्वचित् उद्वेगकारिणी। उत्तमा मध्यमा भूमिर् अधमा चेति सा त्रिधा, विभक्ता गुणभेदेन शास्त्रज्ञः पूर्वसूरिभिः। अतः पूर्वसूरिभिः
शास्त्रज्ञैः गुणभेदेन भूमिः उत्तमा मध्यमा अधमा चेति त्रिधा विभक्ता। रसवर्ण स्पर्श गंधैर अन्यैरपि च लक्षणाः परीक्षयेत् इमां भूमिं वास्तुयोग्या बुधोत्तमैः। भूमेः परीक्षा विषये बहु दीर्घम् अत्र विस्तृतं वर्णनं क्रियते। एतादृशं रसः वर्णः स्पर्शः गन्धश्च अन्यैः लक्षणैः युक्ताम् इमां भूमिं वास्तुयोग्या वा न वा इति बुधोत्तमैः विद्वद्भिः परीक्षयेत्। गोमूत्र गोमय क्षीर दधि मध्वान्य गंधभाग समान गंधा मदिरा माद्विके बमदाचवैः शालिपिष्टिक गंधैश्च धान्य गंधैश्च या तथा प्रशस्ताखिल वर्णानाम् इदृक् गंधाव सुंदरा इत्यादि गंधैः युक्ता भूमिः सर्ववर्णानां कृते योग्या भवति इत्युक्तमस्ति। सीता रक्ता च पीता च कृष्णा चैव क्रमान्मही विप्रादीनां हि वर्णानां सर्वेषामथवा हिता। शुभ्रा रक्ता पीता कृष्णा च भूमिः क्रमशः विप्रादीनां वर्णानां कृते अथवा सर्वेषां कृते हितकारिणी भवति। माधुर्य मृत्तिका भूमिर्देवा विप्रहितप्रदा तथोदुम्बर वृक्षाढ्या श्वेतवर्णा च भूरपि उदिच्छाञ्च जलोपेता भूरियञ्चोत्तमा मता कषाय मृत्तिका भूमि रक्तवर्णा च भूरपि। माधुर्यः तथा कषाय मृत्तिका युक्ता औदुम्बर वृक्षैः युक्ता श्वेतः तथा रक्तवर्णा उदिच्छां जलयुक्ता भूमिः देवः तथा ब्राह्मणानां कृते अतीव उत्तमा हितप्रदा च मन्यते। पूर्वभाग जलोपेता तथा श्वत्थद्रुमान्विता विपुला लोहयुक् भूमिः क्षत्रियाणां हितप्रदा। यस्यां भूमौ पूर्वभागे जलं वर्तते तथा यत्र अश्वत्थवृक्षाः सन्ति यत्र भूमिः अतिलोहयुक्ता अस्ति सा भूमिः क्षत्रियाणां कृते अत्यन्तं हितकारिणी भवति। नातिकृष्णा न रक्ता च प्लक्ष्मद्रुमसमन्विता दक्षिणायाञ्जलोपेता नातिनिम्नोन्नतस्थला भूरियं वैश्यजातानां बलसम्पत्करा मता कटुमृत्स्ना कृष्णवर्णा वटवृक्षसमन्विता। या भूमिः न अतिकृष्णा न रक्ता अस्ति यत्र वटः तथा प्लक्षवृक्षाः सन्ति यस्यां भूमौ दक्षिणायां जलं वर्तते या न अतिनिम्नोन्नतस्थलयुक्ता या कटुः कृष्णवर्णा च अस्ति सा भूमिः वैश्यवर्णे उत्पन्नानां जनानां कृते अतीव बलं सम्पत्तिः प्रदायिका भवति इति मन्यते। वारुण्यामुदकोपेता क्षूद्राणां क्षेमकारिणी इत्येव जातिभेदेन कथितं भूमिलक्षणम्। यत्र वरुणस्य दिशि जलं वर्तते सा भूमिः क्षुद्राणां कृते क्षेमकारिणी भवति इति जातिभेदेन भूमिलक्षणं कृतमस्ति। अत्र एषः शब्दः प्रयुक्तः यतोहि तत्र ग्रन्थे अपि तथैव लिखितमासीत्। लघुसैकत संयुक्ता स्पर्श सुखस्पर्शितापि वा निबिडास्पादितो याढ्या समीप जलवर्षिणी मधुगंधा मधु पुष्पगंधा सर्पिगंधा च भूरपि स्थिरवर्णा च भूषस्ता सर्ववास्तुषु कीर्तिता। किंचित सैकतयुक्ता स्पर्श सुखदायिनी निबिड़ा मधुर जलयुक्ता समीपम जलवर्षिणी भूमिः यस्याः गंधः मधुः पुष्पं सर्पिः इव भवति या स्थिरवर्णा अस्ति तादृशी भूमिः सर्ववास्तुषु योग्या इति कीर्तिता। घर्मागमे हिमस्पर्शा यास्यादुष्णा हिमागमे प्रावृष्येष्णा हिमस्पर्शा सा प्रशस्ता वसुंधरा। उष्ण वातावरणे हिमस्पर्शः इव शीतला शीत वातावरणे उष्णा पर्जन्यकाले उष्णा शीतला च भूमिः अतीव कल्याणकारिणी प्रशस्ता च भवति। एतादृशी स्पर्श सुखदायिनी भूमिः योग्या इति कथ्यते। मृदंगवल्लकी वेणु दुन्दुभीनां समाध्वनौ द्वीपाद्वौप्यसमस्वानां चेति स्युर्भूमयः शुभा। मृदंग वल्लकी वेणुः दुन्दुभिः इत्यादि वाद्यैः समानाः ध्वनैः युक्ता भूमिः शुभकारिणी मन्यते। सा भूमि उत्तमाज्ञेया त्रिरात्रांकुरवर्धिनी सा मध्यमा च विज्ञेया पंचरात्रांकुरप्रदा मंदांकुरप्रदा भूमि अधमा चेति गद्यते सा वर्जा सर्वकार्येषु बीजानां क्षयकारिणी। यथा भूमेः गन्धः वर्णः रुचिः स्पर्शद्वारा परीक्षा भवति
तथैव भूमेः जननक्षमतायाः परीक्षां बीजानां वपनेन करणीया। तद्वारा उत्तमा मध्यमा अधमा भूमेः परीक्षां कृत्वा अधमा भूमिः त्यक्तव्या। तथैव कण्टकवृक्षैः युक्ता, वल्मीकैः अस्थिभिर्युक्ता, रन्ध्रैः युक्ता, मूषकः, वराहः, गर्दभः, व्याघ्रः, मार्जारः, वृश्चिकः, शार्दूलादि हिंस्र पशुभिः युक्ता भूमिः तथा अदूषिता भूमि वर्जा इति उक्तमस्ति। एवञ्च सर्ववास्तुषु हानिदा इति उच्यते। तद्वत् श्मशानस्य समीपस्था, काष्ठचूर्णयुक्ता, भूकम्पनेन स्खलिता, अग्निना हानिप्राप्ता भूमिः शुभेच्छुभिः सर्वदा वर्जाः। तदनन्तरमेव दिङ्निर्णयः करणीयः। दिङ्निर्णयं कर्तुं सर्वकार्यार्थसिद्धये आदौ कालं परीक्षेत। कालो हि सर्वजीवानां शुभाशुभफलप्रदाम्। कालादिक्रमणे दोषो द्रव्यहानिश्च जायते। देवानामपि देवीनां विप्रादीनां विशेषतः। सर्वजीवानां शुभाशुभफलप्रदायकः कालः एव। अतः सर्वकार्याणां सिद्ध्यर्थं पूर्वं कालनिर्धारणं करणीयं। तदनन्तरमेव दिङ्निर्णयः करणीयः। कालातिक्रमणे देवानां देवीनां च विशेषतः विप्रादीनामपि दोषः द्रव्यहानिश्च जायते। इष्टिकान्यसनं शस्त्रं शुभकाले विशेषतः, तस्मात् सर्वप्रयत्नेन शुभं कालं न लङ्घयेत्। विशेषतः इष्टिका स्थापनं शुभकाले हितकारकम्, तस्मात् सर्वप्रयत्नेन शुभं कालं न लङ्घयेत्। अतः एव दिङ्निर्णयार्थं शुभकालं निर्णयेत्। तदनन्तरं पूर्वादिदिग्ज्ञानार्थं सूर्यप्रकाशद्वारा पृथिव्यां प्राप्ता छायायाः आकारस्य माध्यमेन शङ्कुस्थापनविधिः करणीयः। तद्वारा प्राचीं निश्चित्य सर्वदिक्षोः अनुमानं करणीयम्। अत्र शङ्कुस्थापनविधेः दीर्घ विस्तृतवर्णनं नास्ति। भूमिग्रहणविधिः। दिङ्निर्णयस्य अनन्तरं भूमिग्रहणार्थं विशिष्टविधेः उल्लेखः विश्वकर्म वास्तुशास्त्रे अस्ति। अत्र विशिष्टभूमिः यस्य वर्णस्य कृते योग्या भवति तदनुसारं विविधानां धातूनाम् उपयोजनस्य विधि अत्र वर्णिता। यस्यां भूम्यां या न्यूनता अस्ति सा दूरीकर्तुं तस्याः योग्यतायाः स्थिरीकरणार्थं तत्र सकारात्मिक ऊर्जायाः निर्माणार्थं च विविध धातवान् भूम्यां स्थापनेन तत्रत्यः दोषनिराकरणं भवति इति कथ्यते। शिलान्यासः। समीकृते स्थले पूर्वम् ऐशान्यां खननं शुभं, वारुण्याम् अथवा कार्यं शुभकाले विशेषतः। इष्टिकान्यसनात् पूर्वं पूरयेत् गर्भमादरात्, स च विप्रादिभेदेन चतुर्धा सन्निगद्यते। शिलान्यासार्थं विशेषतः शुभकाले समीकृते स्थले पूर्वम् ऐशान्यां वारुण्यां वा खननकार्यं शुभं हितकरं च। तथैव इष्टिकान्यसनात् पूर्वम् आदरात् पृथिव्याः गर्भं विप्रादिभेदेन चतुर्धा पूरयेत् इति सन्निगद्यते। ब्राह्मं गर्भं पूरयेतु पुस्तकैर्यज्ञसूत्रकैः, क्षात्रं गर्भं पूरयेतु खड्गछत्रादिभिर्दृढं, वैश्यं गर्भं पूरयेतु तुलाद्रव्यादिकैरपि, क्षुद्रं द्रव्यं पूरयेत् च सीरकैर्वस्त्रकैरपि। एतादृशं गर्भपूरणेन तत्रत्यानां सुखं दिव्यं यावत् गर्भो न नश्यति। तस्मात् गर्भो शिल्पीवरैर् अशाश्वतं कारयेत् भुविः। एवम् उक्तमत्र। एवं विशेषतः देवालये देवगर्भे रत्नस्य न्यसनं तथा च सर्वेषु दैववास्तुषु सौवर्णस्य भाजनं शुभम् इति उक्तम्। एवं सुवर्णं, रजतं, ताम्रम् इत्यादयः धातवः संस्थाप्य गन्धमालाभिः अर्चनां करणीया। तदनन्तरं शिल्पी तां मृदाम् आच्छाद्य हृदि वास्तुनाथं स्मरेत्। तेन यथा भुविः नित्यशः स्त्रीगर्भेण जीवो वर्धते तथा जीवराशिस्तु भूगर्भमाहात्म्यात् वर्धते। तस्मात् शिल्पीवरैः भूमिगर्भं शाश्वतं कारयेत्, येन तत्रत्यानां जनानां दिव्यं सुखं भवति यावत् गर्भो न नश्यति। एतदर्थं स्थपतिः, सूत्रधारः, तक्षकः इत्यादीनां साहाय्यं स्वीकरणीयम्।
वास्तुशास्त्रम् इत्युक्ते पर्यावरण सूर्यप्रकाशः नैसर्गिकी सम्पत्ति च इत्यादीनां समतोलं कृत्वा सुखशान्तिप्रदायकं गृहनिर्माणशास्त्रम् अस्ति। वास्तुशास्त्रम् एका कला तथा विज्ञानमस्ति यस्मिन् पर्यावरणस्य हानिम् अकृत्वा तस्य समतोलं साधयित्वा विशिष्टया पद्धत्या तादृशं भवननिर्माणं भवति येन मनुष्यः सन्तुष्टः सुखी च भवेत्। गृहनिर्माणस्य चिन्तनं यदा भवति तदा गृहस्य योजनायाः आरेखनम् इति प्रथमं सोपानम्। एतस्मिन् गृहं तथा गृहस्थस्य आधीनस्य कार्ये कापि बाधा न भवेत् एतादृशी वास्तुरचना भवितव्या। तदर्थं वास्तुपदविन्यासः वास्तुपुरुषरचना इत्येतयोः उल्लेखौ विश्वकर्म वास्तुशास्त्रे समराङ्गणसूत्रधारे वास्तुरत्नाकरे मयमते वराहमिहिर संहितायां च अस्ति। समरांगण सूत्रधारे 81 पद वास्तु, शतपद वास्तु, 64 पद वास्तु, 16 वास्तु इत्यादीनाम् उल्लेखोऽस्ति। तथा मंडूकपदं, पूर्णमंडूकपदम् इत्यादीनामपि उल्लेखोऽस्ति मयमतस्य 7मे अध्याये। वास्तुपुरुषाकृतिः पदयोजनायाः समये एतत् चिन्तनम् अवश्यं करणीयम् यत् वयं गृहनिर्माणं गृहजनानां सुखार्थं स्वास्थ्यार्थं च कुर्मः। परं नूतन भवन निर्माणानन्तरं यदा जनाः सुखं स्वास्थ्यं समाधानं न प्राप्नुवन्ति तदा एषः वास्तुदोषः वा इति चिन्तयन्ति। अतः एव भवन निर्माणात् पूर्वमेव वास्तुशास्त्रदृष्ट्या चिन्तनं कृत्वा एव नूतन गृह निर्माणं करणीयं येन गृहं मानवस्य दुःखस्य कारणं न भवेत्। एतदर्थं वास्तुशास्त्रे पदयोजनायां मर्मवेदानाम् उल्लेखोऽस्ति। तेषु वास्तुनिर्माणं भवति चेत् तद् दुःखस्य कारणं भवितुमर्हति, अतः तत् वर्जनीयम्। वास्तुशास्त्रे वास्तुपुरुषाकृतिद्वारा भूम्यां विविधेषु स्थानेषु देवतानां नामानि उक्तानि, स्थानानि अपि उक्तानि। ईशान्यादिक्रमेण देवतानां वर्णनम् अत्र कृतमस्ति। यथा ईशान्यः पर्जन्यः, जयन्तः, महेन्द्रः, आदित्यः, सत्यः, वृषः, अंतरिक्षः, अग्निः, पूषा, वितथः, राक्षसः, यमः, गंधर्वः, भृंगराजः, मृषः, पितृः, दौवारिकः, सुग्रीवः, पुष्पदन्तः, जलाधिपः, असुरः, शेषः, रोगः, वायुः, नागः, मुख्यः, भल्लाटः, सोमः, मृगः, अदितिः, दिति इत्यादयः 32 बहिस्थः देवताः। आपः आपवत्सः देवता, अन्तस्थः देवता, तथैव सविन्द्रः, सवित्रः, इन्द्रः, इन्द्रराजः, रुद्रः, रुद्रजयः इत्यादि अपि वर्तन्ते। आर्यः, विवस्वान्, मित्र, भूधरः इत्यादयः काश्चन देवताः सन्ति। ताः मध्यभागे स्थितस्य ब्रह्मणः अभिमुखाः भवन्ति। ब्रह्मणः स्थानं मध्यभागे स्वयंभूः अस्ति। 64 पद वास्तु। अत्र 64 पदानि सन्ति यानि चतुष्कोणे समानेन विभाजितानि सन्ति। मध्ये 4 पदानि ब्रह्मणः, आर्यकादि 4 देवतानां पूर्वादिक्रमेण 3 पदानि, आपादि देवतानां स्थानं कोणे अर्धभागे, महेन्द्रः, राक्षसः, पुष्पदन्तः, भल्लाटानां 4 दिक्षु 2 पदे, जयन्तादीनाम् 1 पदम्, ईशादीनाम् 8 कोणेषु सार्धपदानि सन्ति। एवं विद्वद्भिः सर्वदेवतानां प्रदक्षिणाक्रमेण स्थापनं कृत्वा स्वस्वस्थाने ब्रह्माभिमुखं सर्वासां देवतानां स्थापनं करणीयम्। 81 पदवास्तु। एवमेव 81 पदवास्तोः, शतपदवास्तोः च रचना भवति। केवलं पदानुगुणं ब्रह्मणः स्थानं वर्धनीयम्। यथा 81 पदवास्तु मध्ये ब्रह्मणः मध्ये 9 स्थानानि सन्ति। अत्र प्रेजेंटेशन मध्ये आकृति अपि अस्ति, परं तत् दर्शयितुं न शक्नोमि इदानीं। पदानि सन्ति। मध्ये भूम्यां वास्तुपुरुषाकृतिः अस्ति, यस्य शिरः ईशान्याम् अस्ति। विविधाः देवताः अपि पदानुरूपाः विभाजिताः सन्ति। देवतानां पदैरित्थं संविभक्तैः पृथग्विधैः स्थपतिः प्रयतः कुर्यात् वास्तुमित्थं पुमाकृतिम्। स्थपतिना प्रयत्नपूर्वकं वास्तुपुरुषाकृतिं विलिख्य प्रत्येक देवतानां पदं पृथक् पृथक्
यथा उक्तमस्ति तथैव विभाजनीयः। शिरस्तस्याग्निरुद्दिष्टं दृष्टिरित्यम्बुदाधिपौ जयन्तादितिश्चाश्च कर्णौ वायुर्मुखे स्थिता। अर्कः स्यात् दक्षिणे वामे भुजे सोमः प्रतिष्ठितः महेन्द्रचरणौ साप वत्सयोरुरसि स्थितौ। स्तनेर्यमा दक्षिणे स्यात् वामे च पृथ्वीधरः यक्ष्मारोगश्च नागश्च मुख्यो भल्लाट इत्यमी। दक्षिणेतरमेतस्य बाहुं देवाः समाश्रिताः सत्यो भृशो नभो वायुः पूषा चेत्यथ दक्षिणम्। पञ्चापि बाहुमेतस्य संश्रितास्त्रिदिवौकसः सवित्र सवितारौ च रुद्रशक्तिधरावपि। चत्वारो अमिकुलाधीस्थाः करयो हृदि च स्वभूः वितथौक क्षतौ पार्श्वे दक्षिणेस्य व्यवस्थितौ। एवं तत्र वर्णनं कृतमस्ति। वामे पुनः स्थितावस्य देवौ शेषासुराभिधौ मित्राभिधौ विभस्वाञ्च द्वावप्युदरमाश्रितौ। यमश्च वरुणश्चोर्वी क्रमात् दक्षिणवामयोः केन्द्रमध्ये स्थितावस्यासुराविन्द्रजयाभिधौ। गन्धर्वभृङ्गौ समृगौ जङ्गां सव्यामथेतरं द्वास्थः सुग्रीवपुष्पाख्यां संश्रिता पितरोऽङ्गाः। एवं पुरुषाकृतिः वास्तुपुरुषरचनायाम् एकं हृदयं, चत्वारि मर्मस्थलानि तथा कर्णः इत्यादयः महत्वपूर्णस्थानानि सन्ति। वास्तुपुरुषस्य मुखं, हृदयं, नाभिस्थलं, मस्तकं, स्तनद्वयम् एतानि 6 मर्मस्थलानि इत्युच्यन्ते। ये अन्तःस्थः 13 सुराः बाह्यतश्च 32 स्थानानि, तेषु शिराः वंशाः च तेषां मर्माणि। मुखे हृदि नाभौ च मूर्ध्नि च स्तनयोस्तथा मर्माणि वास्तुपुंसोऽस्य षण्महान्ति प्रचक्षते। अन्तःत्रयोदश सुरा 32 बाह्यतश्च ये तेषां स्थानानि मर्माणि शिरा वंशाश्च तेषु च। चतुर्षपि विभागेषु शिरायाश्चतुर्दिशं मर्माणि तानि चोक्तानि द्वारमध्यानि यानि च। चतुर्षपि विभागेषु चतुर्दिशः याः शिराः यानि द्वारमध्यानि तानि मर्माणि च उक्तानि। अतः एतेषु मर्मस्थलेषु द्वारं, भित्तिः, स्तम्भः इत्यादीनां निर्माणं न करणीयम् इति मनसि स्थापनीयम्। भित्तिर्विस्तृतमध्येन द्वारमध्येन दारुणः मर्म यत् पीड्यते येन गृहं तत्रोच्यते फलम्। द्वारैर्वा भित्तिभिर्वा अपि मर्माणां परिपीडनं दौर्गत्यं गृहिणः प्राहुः कुलहानि मथापि वा। एवं विस्तृतमध्येन भित्तिः यद्वा येन मध्येन यद् मर्म पीड्यते तत्र गृहे दारुणं फलमुच्यते। द्वारैः भित्तिभिः वा मर्माणां परिपीडनं भवति चेत् गृहिणः दौर्गत्यं, स्वामिक्षयं, स्त्रीहानिः अथवा कुलनाशं वा प्राप्नुवन्ति इति प्राहुः। तथा च कर्णे भवन निर्माणं भवति चेत् चोरभयं, द्रव्यहानिः, शोकः, कलहः इत्यादयः परिणामाः संभवन्ति। अतः वास्तुपुरुषस्य योग्यस्थाने योग्यव्यवस्थायाः योजना करणीया येन उपरोक्ताः परिणामाः न सम्भूयात्। गृहे सर्वव्यवस्थाः, कूपः, गृहं परितः स्थानम्, अन्तर्रचना, वृक्षाः, यानव्यवस्था इत्यादि सर्वम् उचितस्थानेषु भवतु इत्यस्य मुहूर्तचिन्तामणि ग्रन्थस्य 12 अध्यायस्य 20 श्लोके उल्लेखोऽस्ति। वास्तुपुरुषमण्डलानुरूप गृहरचना। अत्र मण्डलस्य प्रत्येकः चतुष्कोणः समानः अस्ति। विशिष्टेन क्रमेण तत्र देवतानां स्थापनं कृतमस्ति। तदनुसारं प्रत्येकं स्थानं विशिष्ट दैविक ऊर्जायाः क्षेत्रमस्ति। नाभिस्थलमेव प्रत्येक व्यक्तेः उगमस्थानं भवति, तथैव वास्तुपुरुषस्य अपि तदेव ब्रह्मस्थानमुच्यते। तेन विना न किमपि शक्यते। तदेव वास्तुपुरुषस्य गृहस्य अपि सर्वस्वं भवति। सैव शून्यः, सैव बिन्दुः, तदेव ऊर्जायाः स्रोतः। एतत् ब्रह्मणः स्थानं विविध देवताभिः व्यापितं वर्तते। वास्तुपुरुषस्य शिरात् पादपर्यन्तम् एकः कर्णः दृश्यते। तस्य विलोमः आग्नेयतः वायव्यपर्यन्तं नाभिद्वारा द्वितीयः कर्णः भवति। तेन वास्तुपुरुषस्य भागद्वयं भवति। एकः नाभितः उपरिस्तात्
द्वितीयः नाभिस्थात् अधः इति। नाभितः उपरि यः भागः वर्तते सः शरीरस्य ऊर्जा प्रवाहकः भवति। मस्तिष्कं, हस्तौ, पुरस्थानम् इत्यादयः ऊर्जा प्रवाहकाः सन्ति। अतः वास्तुपुरुषस्य अंगदृष्ट्या एते भागाः वास्तोः देवगृहं, पाकगृहं, भोजनशाला, बाह्यप्रकोष्ठः इत्यादिषु विभज्यन्ते। नाभितः अधस्तात् यः भागः तत्र नाभितः अधस्तात् सर्व अवयवाः अंतर्भवन्ति। एते ऊर्जा उत्सर्जकाः भवन्ति। ये वास्तु मध्ये शयनगृहं, स्नानगृहं, शौचालयः इत्यादिषु विभाजिताः भवन्ति। इदानीं शाला विधानम्। वास्तुशास्त्रस्य प्रत्येक ग्रंथे शाला इति शब्दः प्रयुज्यते। अद्यत्वे तस्य कृते वयं रूम अथवा प्रकोष्ठः इति वक्तुं शक्नुमः। तदनुसारम् एकशाला, द्विशाला, त्रिशाला, चतुश्शालादीनाम् उल्लेखोऽस्ति। तथा च एकतः 12 पर्यन्तम् 12 अट्टात्मक गृहाणामपि उल्लेखोऽस्ति। प्रत्येक गृहस्य भूमिका इत्युक्ते बेस्, भित्तयः, द्वाराणाञ्च मानकानि हस्तदण्डादिद्वारा उक्तानि। अद्य सीमेंट इत्यस्य भवननिर्माणार्थम् उपयोगं भवति। तथैव पूर्वं सुधा, सिकता, दुग्धं, दधि, घृतं, मधुः इत्यादीनां मिश्रणस्य उपयोगं कुर्वन्ति स्म। काष्ठकार्याणि यथा काष्ठवस्तुः स्तम्भः, छतम्, आसन्दः, द्वाराणि, सन्धियोगः इत्यादीनां मानकानां च अत्र विस्तृतं वर्णनं मयमत ग्रंथे प्राप्यते। दिशानुरूप गृहरचना। दिशानुरूप गृहरचनायाः वर्णनं मुहूर्त चिन्तामणि ग्रंथे प्राप्यते। तद्यथा स्नानस्य, पाकशयनास्त्र, भुजेश्च धान्य, भाण्डार, दैवत गृहाणि च पूर्वतः स्युः। तन्मध्योत्थमथनाज्य पूरिष विद्याभ्यास रवरोदन औषध सर्वधाम इति मुहूर्त चिंतामणि ग्रंथे अस्ति। प्राच्यां स्नानगृहम्, आग्नेये पाकगृहं, दक्षिणायां शयनगृहं, नैऋत्यां शस्त्रागारं, प्रतीच्यां भोजनगृहं, वायव्ये धान्यालयः, उदीच्यां भाण्डारगृहं, ईशान्यां देवगृहम् उत्तमम् इति मन्यते। प्राच्यां तथा आग्नेये दधिमन्थन स्थानं, दक्षिणे आग्नेये घृतस्थापन स्थानं, दक्षिण नैऋत्ये शौचालयः, प्रतीचि नैऋत्ये विद्याभ्यासगृहम्, अभ्यासिका च, उदीच्यां वायव्ये शयनगृहम्, उदीचि ईशान्याञ्च औषधगृहं, प्राच्याम् ईशान्याञ्च सर्वधाम भवतु। अत्र सर्वधाम इति बैठक इति वयं वदामः इति अहं चिन्तयामि, यत् हाल् इति सर्वधाम भवितुमर्हति। दीपव्यवस्था। दीपालय दक्षिण दिक् विभागे सदा इति वास्तुराजवल्लभ ग्रंथे उक्तमस्ति। गृहे दीपस्थापन व्यवस्था दक्षिणायां भवतु, मध्ये वामतः वा अशुभः, वामतः देवगृहं भवतु। जल व्यवस्था। मुहूर्त मार्तंड ग्रंथे जल व्यवस्था विषये उक्तमस्ति। स्नानग्निस्वपि वस्त्र भोजन पशु द्रव्यामरौक स्थितिं पूर्वादौ जलभिरितुर्दिशिं परं वायोरपांगमूत्रकम् अल्प शक्तिभुवां यथा रुचिं परे गेहस्य दक्षे घरटम्बूल उलुख चुल्लिका पितृपद प्रक्षालनान्युचिरे। अत्र मुहूर्त मार्तंड ग्रंथे कूपः ईशान्यं भवतु, नैऋत्ये वस्त्रादीनां कृते स्थानं, वायव्ये पशुगृहं, स्नानगृहं, मूत्रपुरुषोत्सर्ग स्थानं, दक्षिणायां चुल्लिका, घरट्टः, मूसलः, उलूखः, पितृपद प्रक्षालन स्थानं भवतु इत्युक्तमस्ति। एवं वास्तुशास्त्रानुरूपा अत्र व्यवस्था उल्लिखिता अस्ति। इदानीं पश्यामः वास्तुशास्त्रं तथा विज्ञानं तस्य कः सम्बन्धः इति। वास्तुशास्त्रम् इति सौर ऊर्जा, ज्योतिषशास्त्रं, पृथिव्याः गुरुत्वाकर्षण शक्तिः, पर्यावरणस्य रासायनिक समतोलः इत्यादिभिः सह सम्बन्धितः वर्तते। अत्रापि एकं चित्रमस्ति। तेन सहैव अंतरिक्ष ऊर्जा, पृथ्वी, आपः, तेजः, वायुः, आकाशश्च इत्यादीनां पंचतत्वानां समतोलस्य प्रयत्नः
वास्तुशास्त्रे भवति। पंचतत्वानि मनुष्यस्य शरीरे तस्य गृहे मंदिरे वा सर्वत्र व्याप्तानि सन्ति, सर्वत्र एव तेषाम् अनुभूतिः भवति। पंचमहाभूतैः निर्मिता एषा सृष्टिः अष्टादिक् पर्यावरणं सूर्यः एतेषाम् ऐक्येन समन्वयेन विकसिता विघटिता च भवति। एतेषां परस्पर सम्बन्धानां गुणधर्माणां च परिणामः यथा शरीरे भवति तथैव वास्तोपरि अपि भवति। अतः एतेपि वास्तुशास्त्रस्य आधारः। अन्न निर्माणार्थं वनस्पतयः प्रकाश संश्लेषण क्रिया द्वारा सूर्यप्रकाशे विद्यमानं कार्बन डाइऑक्साइड इत्यस्य शोषणं कृत्वा पर्यावरणे ऑक्सीजन निक्षिपन्ति। वनस्पतयः सूर्यद्वारा एतादृशं पर्यावरणस्य सन्तुलनं कुर्वन्ति। सूर्यः पृथिव्याः जनकः इति मन्यते। सप्तवर्णैः युक्तः सूर्यः द्विविधः रश्मिभिः युक्तः भवति, यथा अल्ट्रावायलेट रेज तथा इंफ्रारेड रेज। वास्तुशास्त्र दृष्ट्या वास्तुपुरुषाकृत्याः देवतानां नामानि तथा पदविभागान् पश्यामश्चेत् तानि उपरोक्त रश्मिभिः समानाः दृश्यन्ते। सूर्यकिरणैः अंतर्भूत विटामिन डी अस्माभिः प्राप्तं भवति। प्रातःकालस्य अल्ट्रावायलेट रेज अर्थात अतिनीलकिरणाः अपि अतिमहत्वपूर्णाः सन्ति। प्रातःकाले सूर्यरश्मिषु प्रकाशस्य आधिक्यम् औष्णं न्यूनं वर्तते, अतः एव प्रातःकाले सूर्यरश्मेः महत्त्वम् अस्ति। सूर्यकिरणानां परिणामः मानवशरीरे यथा भवति तथा वास्तोपरि भवति। अतः एव भवननिर्माणसमये अधिकः सूर्यप्रकाशः वायोः च स्थितिं दृष्ट्वा रचनां करणीया। उद्यानं स्नानगृहं पाकगृहं च क्रमशः प्राच्यदिशि आग्नेये वा, कूपः देवगृहं च ईशान्यां भवतु इति मन्यते। यतोहि पर्जन्यदेवतायाः स्थानम् ईशान्यं वर्तते, इत्युक्ते पृथिव्यां जलस्य दिक् ईशान्या वर्तते। अतः एव सा पवित्रा इति मत्वा तत्र कूपः देवगृहं च भवतु इति उच्यते। आदिनस्य प्राची प्रतीचि प्रवासे सूर्यः उत्तरायण समये अपि तौलनिकदृष्ट्या दक्षिण विभागे एव भवति। मध्याह्ने सूर्यः यदा प्रतीच्यां गच्छति तदा सूर्यस्य उष्णता वर्धते। तस्मिन् समये इंफ्रारेड रेज अंतर्भूताः भवन्ति। तानि किरणानि मनुष्यस्य कृते हानिकारकानि विघातकानि च भवन्ति। प्रायः तदर्थं मध्याह्नस्य उष्णतायाः विपरिणामः मा भवतु, अतः नैऋत्या वर्जा, तथा च तत्रत्य भवन निर्माण कार्यम् उन्नतं भवेत् इत्युक्तं स्यात्, येन भवनाय किरणानां पीडा मा भवेत्। नैऋत्य ईशान्य औष्ण्यस्य भेदेन पृथिवीं परितः एकः द्वन्द्वः भवति। उद्यानं स्नानगृहं पाकगृहं च क्रमशः प्राच्यदिशि आग्नेये वा, कूपः देवगृहः ईशान्यां भवतु इति मन्यते। यतोहि पर्जन्यदेवतायाः स्थानं, क्षम्यताम्, अत्र यतोहि पर्जन्यदेवतायाः स्थानम् ईशान्ये वर्तते, इत्युक्ते पृथिव्यां जलस्य दिक् ईशान्य वर्तते। अतः एव सा पवित्रा इति मत्वा तद् रिपीट् अभवत् किञ्चित्। पश्चिम दक्षिणे औष्णिकं द्वन्द्वम् इत्युक्ते थर्मोकपल भवति। तस्यैव नैऋत्यां चुम्बकीय क्षेत्रे परिणामं भूत्वा वैषम्य निर्मितिः भवति। अतः दक्षिणदिशा यमस्य दिशा इति मन्यते इति भाति। वास्तुशास्त्र दृष्ट्या जलस्य स्थानम् ईशान्यं वर्तते, यतः यदा जले सूर्यकिरणानि पतन्ति तदा किरणानां ध्रुवीकरणं भवति। एतानि किरणानि मानवस्य मस्तिष्के यदा पतन्ति तदा तस्य कार्यशक्त्यां वर्धनं भवति। तेन मनुष्यस्य मस्तिष्कस्य कार्यशक्तेः वर्धनं भवति। मानवजीवने स्थैर्यं भवति। अतः ऊर्जायाः स्रोतः ईश्वरस्य स्थानम् इति मत्वा देवगृहम् अस्मिन्नेव दिशि भवतु इति उक्तं स्यात्। एवमेव पाकगृहम् आग्नेये अस्ति। एषा अग्नेः दिशा उच्यते। ऊर्जायाः परिणामाः आग्नेये भवन्ति। अतः उष्णवेला तथा विरलवायुः अत्र अधिकं वर्तते। मध्याह्नकाले इंफ्रारेड किरणानां प्रभावम् अधिकं भवति।
एताः रश्मयः मानवस्य जीवनं प्रभावितं कुर्वन्ति। यदा ताः जले पतन्ति तस्य दुष्परिणामेन दुःखप्राप्तिः भवति। अतः अस्यां दिशि केवलम् अग्नेः स्थानं, तदर्थं पाकगृहमेव भवतु, जलव्यवस्था न। नैऋत्ये उन्नतवृक्षाः, उन्नतभित्तिनिर्माणं भवति, तत्र द्वाराणि, वातायनानि, जलञ्च वर्ज्यम् इति मन्यते। यतः तत्र इन्फ्रारेड् रेस् तीव्रपरिणामाः किरणानां तीव्रपरिणामाः भवन्ति। ईशान्यां शौचालयः, सेप्टिक् ट्याङ्क् वर्जः, यतः प्रातःकालस्य अल्ट्रावैलेट् किरणानि तैः प्रभाविताः भवन्ति, तानि दूषितानि भवन्ति, अतः ते स्वास्थ्यार्थं घातकाः वर्तन्ते। पृथिव्यां बह्वीः गुरुत्वाकर्षणशक्तिरस्ति, सा एकं बृहत् चुम्बकमिव अस्ति। अतः वास्तुशास्त्रे एषा शक्तिः अतिमहत्त्वपूर्णा वर्तते। एतस्याः शक्त्याः प्रभावः पृथिव्याः उदीचितः दक्षिणदिशि वर्तते। पृथिवी स्वस्य परितः प्रतिचितः प्राच्यां भ्रमति, अतः ईशान्यां चुम्बकस्य प्रभावः न्यूनः भवति, तथा चुम्बकीयक्षेत्रं नैऋत्ये अधिकं भवति। पृथिव्यां सर्वजीवेषु लोहतत्त्वं भवति, तस्य अप्रत्यक्षप्रभावः यथा मानवस्य शरीरे तथा वास्तोपरि अपि भवति। अतः एव गृहे दक्षिणे पदं कृत्वा निद्रा न करणीया इति जनाः वदन्ति। पृथिव्याः अक्षेण सा 22.5 अंशेन वक्रा वर्तते। अतः वास्तुभूमेः करणौ ईशान्य, नैऋत्ये तथा आग्नेये, वायव्ये एव उत्तमे। यथा वास्तुपुरुषाकृत्यां दृष्टवन्तः, तत्र चतुष्कोणः वास्तुभूमिः भवति चेत् तत्र ऊर्जायाः प्रमाणं योग्यं भवति। यदि वास्तुभूमिः आयताकारः भवति चेत् चुम्बकीय प्रवाहाय ईशान्यतः नैऋत्ये गन्तुम् अधिकम् अन्तरं भवति। अतः नैऋत्ये चुम्बकीय वैषम्ये विसङ्गतिः भवितुम् अर्हति। तत्र या न पोषका अनुपयुक्ता च भवति। दैर्घ्यं विस्तारप्रमाणं वर्धितं चेत् वैषम्ये वर्धनं भवति, तत् हानिकारकम्। अतः चतुर्भुज वास्तुभूमिः अत्युत्तमा। यतः अन्येषु प्रकारेषु चुम्बकीयक्षेत्रम्, ऊर्जायाः गतिश्च इत्येतयोः असमतोलं वा। वास्तुभूमेः दक्षिणोत्तरदैर्घ्यम् अधिकं भवेत्, तेन मध्याह्नस्य अति उष्णतायां वास्तोः न्यूनातिन्यूनं भागम् आगच्छति। चुम्बकीय रेखायाः छेदनबिन्दुना सह यदा गुरुत्वाकर्षणस्य संघर्षः भवति, तदा विनाशकारी किरणोत्सर्गः भवति। तस्मिन् समये चुम्बकीय क्षेत्रं दक्षिण-नैऋत्ये अधिकं भवति। सृष्ट्यां विविधानां मूलकणानां एलिमेंटरी पार्टिकल्स यदस्ति तेषाम् अस्तित्वमस्ति। एतेषां मूलकणानां विलोपं गुरुत्वे जडत्वे च अधिकं दृश्यते, अतः किरणोत्सर्गः भवति। तदर्थं दक्षिणे जडत्वं भवतु, वास्तोः उन्नतभागः नैऋत्ये दक्षिणे भवतु इति मन्यते। एतादृशं पर्यावरणं तथा मानवस्य सहसम्बन्धः इति वास्तुशास्त्रस्य आधारः। अंतरिक्ष विकिरण प्रक्रिया, कॉस्मिक रेडिएशन वातावरणे भवति, यत् अल्ट्रावायलेट रेज सन्ति, एंटर फ्रॉम ईस्ट डायरेक्शन, infrared rays enter from south direction, magnetic power enter from north direction, carbon dioxide enter from south, oxygen enter from east direction. According to this nature arrangement, you should develop your house for getting positive energy. एतत् पूर्णं विवरणमस्ति डॉक्टर रितेश लोया, वैज्ञानिक दृष्टिकोण वास्तुशास्त्रम् इति तस्य पुस्तकमस्ति। तत्रत्य वास्तुशास्त्रं तथा विश्वः, वयं पृथिव्यां निवसामः। पृथिवी वर्तुलाकारा अस्ति, तस्याः त्रिज्या 6400 किलोमीटर अस्ति। यद्यपि एषा बृहती दृश्यते, तथापि अन्तरालस्य एका लघु वस्तुः अस्ति, या सर्वः अन्य वस्तु द्वारा व्याप्ता अस्ति, तदेव विश्वमिति। अतः वास्तुशास्त्रं न केवलं स्वस्य गृहेण सह सम्बन्धितः, अपितु नगरं, राष्ट्रं, देशः, सागरः, तस्य वेलाः, अंतरिक्ष परिवर्तनं, विश्वञ्च
इत्यादिभिः सर्वैः सह सम्बन्धितः अस्ति। सा विश्वस्य, देशस्य, राष्ट्रस्य, ग्रामस्य, गृहस्य च वा मर्यादा वर्तते। तत् एकं सूक्ष्मविज्ञानञ्च। उपसंहारं पश्यामः। मनुष्यः स्वसुखाय शान्तिप्राप्त्यर्थं च प्रयत्नः कुर्वन्ति। सर्वम् अनुरूपं भवति चेत् जनाः सकारात्मकं चिन्तयन्ति, नो चेत् एतस्य कारणं वास्तुदोषम् इत्येव प्रप्रथमं ते चिन्तयन्ति। अतः वास्तुशास्त्रानुसारं गृहनिर्माणं भवति चेत् तत् उत्तमं भवति। प्राच्यां बृहत् प्राङ्गणं भवेत्, मुख्यद्वारं प्राची उदीच्यां भवेत्, ईशान्यां देवगृहं तथा कूपं भवेत्, आग्नेये पाकगृहं वा, दक्षिणे द्वाराणि वातायनानि च, अभ्यासिका प्रतीच्यां, ज्येष्ठानां शयनगृहं तथा भारयुक्तः वस्तुः उदीच्यां भवेत्, यत्र जनानां सतत गमनागमनं भवेत्। सर्वधाम अस्माभिरुक्तं सोपानमार्गः दक्षिणप्रतीच्यां भवेत्, दक्षिणावर्तः च भवेत्। एतादृशी रचनायाः एतानि कारणानि भवितुम् अर्हति। सूर्यः प्राच्याम् उदेति, अल्ट्रावयलेट् किरणानि मध्याह्ने 12वादनपर्यन्तम् उपलब्धानि भवन्ति। प्राच्याम् उद्यानम्, ईशान्यां कूपः, देवगृहं च भवेत्। ते वायोः अतिसूर्यप्रकाशस्य लाभं भवेत्। पर्यावरणम् उत्साहवर्धकं प्रसन्नं च भवेत्। प्रतीचिः अति उष्णा भवति, वायुप्रवाहस्य दिशा प्रतीचितः उदीची इत्यस्ति। एवं उपरोक्त रचनाः किमर्थम् इति अधः उक्तमस्ति। इदानीम् अभियांत्रिकी तत्त्वानि कानि तानि पश्यामः। आस्पेक्ट्स, प्रोस्पेक्ट्स, रूमिनेस, ग्रुपिंग, सर्क्युलेशन, प्राइवसी, सैनिटेशन, एलिगेंस, इकोनॉमी, फर्निचर रिक्वायरमेंट्स एतानि अभियांत्रिकी तत्त्वानि सन्ति। तानि अपि अवधातव्यानि। मानसशास्त्रं, तांत्रिकी विज्ञानम्, अभियांत्रिकी शास्त्रम् इति वास्तुशास्त्रस्य आधारबिन्दवः इति दृश्यन्ते। अतः प्राचीनः विचारः वैज्ञानिकपरिवर्तनं, पर्यावरणस्य परिवर्तनं, सौर ऊर्जा, अभियांत्रिकी तत्त्वानि इत्यादीनां सकारात्मकम् उपयोगं कृत्वा वास्तुशास्त्रानुरूपं योजनं करणीयम्। न्यूनातिन्यूनं दिशानुगुणं व्यवस्थापनं करणीयं, येन सुखकारकभवननिर्माणेन जीवनमपि सुखी भवेत्। एतादृशानां विषयाणाम् अध्ययनार्थं विविधाः ग्रन्थाः अपि उपलब्धाः सन्ति। तेषु उपलब्धानां विविधपदानाम् अर्थनिरूपणम्, उल्लिखितेषु नैके विषयेषु अध्ययनं, यथा शाला इत्यस्य विस्तृतम् अध्ययनमपि अत्र कर्तुं शक्यते। निष्कर्षः, वास्तुरचना समये वास्तुशास्त्रदृष्ट्या चिन्तनं करणीयं। तथैव नैसर्गिकनियमाः, पर्यावरणम्, अभियांत्रिकी तत्त्वानि, मानसशास्त्रम् इत्यादीनां सर्वेषां समतोलं साधयित्वा भवननिर्माणं करणीयं। तदर्थं निपुणवास्तुशास्त्र शास्त्रज्ञस्य मार्गदर्शनं स्वीकरणीयं च। धन्यवादः। धन्यवादः महोदय। नमो नमः। ओके, धन्यवादः धन्यवादः महोदय। धन्यवादः महोदय। भवत्याः भाषणं अत्यन्तं रमणीयमस्ति। सम्पूर्ण वास्तुशास्त्रस्य विवरणानि दत्तवती। धन्यवादाः। इति विषये समयम् अधिकं नास्ति, परन्तु चर्चा कर्तुम् आवश्यकमस्ति। सो तत्कारणात् अहम् आह्वयामि, कोऽपि सन्देहाः सन्ति चेत् पृच्छन्तु इति वदामि। हिंदी अथवा संस्कृत भाषाया प्रश्नः भवति चेत् उत्तमम्। You can ask in Telugu also. We can convert into any language. We will convert into any language you can ask. We will convert to the language required by the speaker. महोदय, हाँ, आपने जो वास्तु का जो सोसाइटीज में, जैसे हम मुंबई में रहते हैं, कोऑपरेटिव हाँ, सोसाइटीज है, अपार्टमेंट्स का जो वास्तु शास्त्र है, आपने ईशान्य में जो भगवान का, आग्नेय में किचन का, नैऋत्य हाँ, ईशान्य में बताया,
जो कोऑपरेटिव सोसाइटी में कैसे लागू होता है? वैसे हम तो ये आधार इसका ये है, जैसे वास्तुशास्त्र की दृष्टि से हर दिशा का उन्होंने बताया है, तो हम अपने घर की, जैसे मेरे घर का एक ही प्रकोष्ठ है, एक रूम है, तो वो मेरा एक ही रूम का अगर घर है तो उसमें मेरी ईशान्य दिशा कौन सी है वो मैं देखूंगी। इस तरह से हम कर सकते हैं। इसका मतलब वो जो साउथ फेसिंग जो अपार्टमेंट्स है, तो दे शुड हाँ, नॉट बी टेकन। नहीं ऐसे नहीं, वो कुछ ग्रंथों में ऐसा भी कहा है कि द्वार का बोल रहे ना आप, दक्षिणे यदा द्वारम भवति तर्हि सा वास्तु सर्वेषां कृते हितप्रदायका न भवति इत्यपि कुत्रचित् उल्लेखः अस्ति, परं व्यापारदृष्ट्या सा अति उत्तमा इति भवति। व्यापारदृष्ट्या तो रेसिडेंशियल है, तो रेसिडेंशियल पर्पसेस। रेसिडेंशियल में हम वो साउथ का एंट्रेंस है तो उसको थोड़ा सा चेंज करके हम वो उसको चेंज करके हम इससे कर सकते, पूर्व से। यानी जैसे बिल्डिंग का गेट अगर दक्षिण में है तो चलेगा, हमारे घर का एंट्री हम जहाँ करते हैं वो पूर्व से होता है तो अच्छा है। इसका मतलब हमने मेन गेट ओपन किए तो सामने वाला का, अगर सपोज इफ यू ओपन द मेन गेट, our main door, so what is the direction that matters? If I open the door, opposite is north, that is north facing. If I open the door, opposite is south, that is south facing, isn't it? तो ऐसा है, ये जो है ना वातावरण और पर्यावरण का मैंने उल्लेख किया है ना, तो कुछ ग्रंथों में दक्षिण के है तो वो वातावरण के अनुसार वहां का गेट हो सकता है। यानी वैसे तो हमारे माइंड में ऐसे रहता है कि दक्षिण दिशा में नहीं होना चाहिए, लेकिन मयमतम ग्रंथ जो है वो दक्षिण का है, तो उस दृष्टि से उन्होंने लिखा है जहां जहां यानी विभिन्न we'll close the session here because we have a lot of time is over now, and वास्तु शास्त्र में प्रश्न है तो बहुत आता है, इसमें संदेह नहीं है, परंतु भवती सम्यक् दत्तवती, सर्व विषयानि सम्यक् दत्तवती। यदि कोई संदेहः सन्ति चेत् पृच्छन्तु, चाट् माध्यमे स्थापयन्तु, अस्माकं चर्चां कृत्वा समाधानं प्रेषयामः। इदानीं अस्माकं मध्ये प्रहलाद कुमार महोदय वक्तुम् इच्छति वा? Yes, sir. Brief time. I want to be brief, but only thing is that the question was about house facing south. In Vastu Shastra, every direction can be converted into good Vastu, provided you stick Ucha and Nicha Sthanas in Vastu Shastra. Therefore, by selecting proper directions for south facing or west facing or north facing, every one of the directions can be converted into good Vastu houses by selecting Ucha and Nicha Sthanas in those directions. And there are number of convenient for different, let us say, Nakshatra Janmas and Rashis and other things also. Therefore, every kind direction is not good for every. Therefore, you have to select proper directions consistent with your own Nakshatra and your own Rashi, and depending on that, you have to select a proper direction. And in a city, there will be always houses facing north, south, east, and west. Therefore, no direction is bad, or we need not, let us say, eliminate south-facing houses or west-facing houses. And I have read number of Vastu Shastras also, from authoritative Vastu text, and best text is that of clearly specifies what kind of houses should be built facing south or west. Thank you. धन्यवाद धन्यवाद महोदय। अहम आह्वयामि कापरे महोदयं, घनपाटी ऋग्वेद घनपाटी महोदय, संस्कृत भारती अध्यक्षः कापरे महोदयम् आह्वयामि, भवतः आशीर्वादं ददातु इति आह्वयामि। कापरे महोदय अच्छा भाषणं करोति चेत्
Oh, he is busy with something else. अस्तु अत्र स्थापयामः एतत् किमपि सन्देह anybody is having doubts or anything, please put your doubts on our group. We will contact the speaker or other experts in Vastu and give the solutions to you. अगर चर्चां करना अस्ति चेत् बहवः विषयानि चर्चां कर्तुं शक्नुमः, परन्तु समयः नास्ति इति क्षमा पृच्छामि। अग्रे गच्छामः। तृतीय व्यासविषये आरम्भं कुर्मः। अत्र स्थापयामः। आम्।